तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। सर्वेषां वा एकवेदानां गुरसो यस्याम सर्वेषां मे वैनमेतद्वेदानां गुरसेनाभिकिञ्चति। शान्तिः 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 सुशान्तिर्भवतु। सर्वारिष्टशान्तिर्भवतु। अनेन पूजनपूर्वकरुद्राभिषेककर्मण कृतेन भवानी शङ्कर महाकालेश्वर महारुद्रप्रियतां नमः सदाशिवा।